श्री शिव अष्टोत्तरशत नामावलि ओ वन्दे शम्भुमुमापतिं सुरगुरुं वन्दे जगत्कारणं वन्दे पन्नगभूषणं मृगधरं वन्दे पशुनाम्पदिं वन्दे सूर्यशशाङ्कवह्नयनं वन्दे मुकुन्दप्रियम् वन्दे भक्तजनाश्रयं च वरदं वन्दे शिवं शङ्करं ॐ नमः शिवाय ॐ नमः शिवाय ॐ नमः शिवाय ॐ शिवाय नमः ॐ महेश्वराय नमः ॐ शम्भवे नमः पिनाकिने नमः ॐ शशिशेखराय नमः ॐ वामदेवाय नमः ॐ विरूपाक्षाय नमः ॐ कवर्धिने नमः ॐ नीलललोहिताय नमः ॐ शङ्कराय नमः ॐ शूलपाणये नमः खट्वाङ्गिने नमः ॐ विष्णुवल्लभाय नमः ॐ शिविविष्टाय नमः ॐ अम्बिकानाथाय नमः ॐ श्रीकण्ठाय नमः ॐ भक्तवत्सलाय नमः ॐ भवाय नमः ॐ शर्वाय नमः ॐ त्रिलोकेशाय नमः ॐ शितिकण्ठाय नमः ॐ शिवाप्रियाय नमः ॐ उग्राय नमः ॐ कपालिने नमः ॐ कामारये नमः ॐ अन्धकासुरसूदनाय नमः ॐ गङ्गाधराय नमः ॐ ललाडाक्षाय नमः ॐ कालकालाय नमः ॐ कृपानिधये नमः ॐ भीमाय नमः ॐ परशुहस्ताय नमः ॐ मृगपाणये नमः ॐ जडाधराय नमः ॐ कैलासवासिने नमः ॐ कवचिने नमः ॐ कठोराय नमः ॐ त्रिपुरान्दगाय नमः ॐ पृषाङ्गाय नमः ॐ वृषभारूढाय नमः ॐ भस्मोद्धूलितविग्रहाय नमः ॐ सामप्रियाय नमः ॐ स्वरमयाय नमः ॐ त्रयीमूर्तये नमः ഓം ഓം അനീശ്വരായ സർവജ്ഞായ ം ഓം ഓ പരമാത്മന ഓം സോമസൂര്യാഗ്നിലോചനായ നമ ഓം ഹവിഷേ നമ ഓം യജ്ഞമയായ ഓം സോമായ നമ ഓം പഞ്ചവക്ത്രായ പഞ്ചവക് ॐ सदाशिवाय नमः ॐ विश्वेश्वराय नमः ॐ वीरभद्राय नमः ॐ गणनाथाय नमः ॐ प्रजापतये नमः ॐ हिरण्यरेतसे नमः ॐ दुर्धर्षाय नमः ॐ गिय नमः ॐ गिरिशाय नमः ॐ अनघाय नमः ॐ भुजङ्गभूषणाय नमः ॐ भर्गाय नमः ॐ गिरिधन्विने नमः ॐ गिरिप्रियाय नमः ॐ कृत्तिवाससे नमः ॐ पुराराधये नमः ॐ भगवते नमः प्रमदाधिपाय नमः ॐ मृत्युञ्जयाय नमः सूक्ष्मतनवे नमः ॐ जगद्व्यापिने ॐ जगद्गुरुवे व्योमकेशाय नमः ॐ महासेनजनकाय नमः चारुविक्रमाय नमः रुद्राय नम ॐ भूतपदये नम ॐ स्थाणवे ॐ दिगम्बराय नमः ॐ अष्टमूर्तये नम ॐ अनेकात्मने नम ॐ सात्विकाय नमः शुद्धविग्रहाय नमः ॐ शाश्वताय नमः ॐ खण्डपरशवे अजाय नमः ॐ पाशविमोचकाय नमः ॐ मृडाय नमः ॐ पशुपदये नमः ॐ देवाय नमः ॐ महादेवाय नमः अव्ययाय नमः ॐ हरये नम ॐ पूषदण्डभिदे नमः ॐ अव्यग्राय नमः ॐ दक्षाध्वरहराय नम ॐ हराय नमः ॐ भगनेत्रभिदे नमः ॐ अव्यक्ताय नमः क्षाय नमः ॐ सहस्रपदे ॐ अपवर्गप्रदाय नमः अनन्दाय नमः ॐ तारकाय नमः ॐ परमेश्वराय नमः इति श्रीशिव सम्पूर्णम्